सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भगवति विश्वासः। सद्यो विवाहितः कश्चन पत्न्या सह समुद्रयात्रां कुर्वन् आसीत्। सागरस्य वैशाल्यं सौन्दर्यं च दृष्ट्वा तौ महान्तं सन्तोषम् अनुभूतवन्तौ। प्रयाणावसरे अनेके द्वीपाः देशाः च ताभ्यां दृष्टाः। सर्वस्यास्य दर्शनात् तौ प्रमुदितान्तरङ्गौ जातौ। अथ कदाचित् समुद्रे हठात् झञ्झावातः समुत्पन्नः। क्षणे क्षणे सः अवर्धत। नौका मज्जनभीतिं प्राप्नोत्। प्रयाणिकाः सर्वे दिग्भ्रान्ताः। सर्वेषां मुखे म्लानता भीतिः च समुत्पन्ना। केचन रोदनम् आरब्धवन्तः। पुनः केचन हे भगवन् त्वमेव रक्षकः इदानीम् अस्माकम् इति प्रार्थितवन्तः। अस्माकं जीवनस्य अन्त्यकालः सन्निहितः इति ते अचिन्तयन्। किन्तु सः तरुणः तु निश्चिन्ततया उपविष्टः आसीत्। तस्य मुखे भीतेः अंशः अपि न दृश्यते स्म। एतत् लक्षितवती तस्य पत्नी अपृच्छत्, वयं सर्वे भीत्या किङ्कर्तव्यता विमूढाः स्मः, किन्तु भवान् तु निश्चिन्ततया तिष्ठति, कथम् एतत् इति। सः तरुणः उत्तरं किमपि अदत्वा झटिति उत्थाय कोशात् खड्गम् आकृष्य तस्याः शिरसः उपरि गृहीतवान्। तदा पत्नी पृष्टवती, मया किमपि पृष्टं? भवान् तु तस्य उत्तरम् अदत्वा एवं कुचेष्टां करोति। किं कुचेष्टायाः अयं समयः इति। तदा तरुणः अपृच्छत्, मया खड्गः गृहीतः यत् ततः भवती किं न भीता? मया किमर्थं भीतिः प्राप्येत? किं भवान् मम शत्रुः न खलु? एवं स्थिते मम भीतिः किमर्थम् इति अपृच्छत् पत्नी। मम हस्ततः खड्गः सुतीक्ष्णः, सः प्राणान् अपि अपहर्तुम् अर्हति। किम् एतद् भवत्या न ज्ञायते? किं तेन मम? सुतीक्ष्णः खड्गः तु अस्ति भवतः हस्ते। भवान् मम आत्मीयः। आत्मीयः कदापि प्राणहरणं कर्तुं नार्हति। अतः न कापि भीतिः मम। यथा मम हस्ते खड्गः तथैव भगवतः हस्ते अस्ति झञ्झावातः। भगवान् मम आत्मीयः। सः कदापि मम अहितं कर्तुं नार्हति इत्यत्र मम दृढः विश्वासः अस्ति। एवं स्थिते झञ्झावातकारणतः अहं किमर्थं भीतः भवेयम्? वयं सर्वे भगवतः पुत्राः। अस्मान् सर्वान् रक्षिष्यति सः एव। अतः एव अहं तु निश्चिन्तः अस्मि। भगवती अनन्यशरणतां यः दर्शयेत् तं भगवान् रक्षेत् एव इत्यत्र कः सन्देहः?